श्रीसूक्तकम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां मे आवह जातवेदो लक्ष्मीमन्पगामिनीं। यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं। श्रियं देवीमुपहवे श्रीर्मा देवी जुषताम। कांसोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामीहोपहवे श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम्। तां पद्मनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यन्तां त्वां वृणे। आदित्यवर्णे तप्सो अधि जातो वनस्पतिस्त्ववृक्षोऽथ बिल्वः। तस्य फलानि तप्सानुदन्तु या अन्तरायाश्च बाह्या अलक्ष्मी। उपेतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रे अस्मिन् कीर्तिं ऋद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाश्यामहयम्। अभूतिम् असमृद्धिं च सर्वानिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम्। ईश्वरीं सर्वभूतानां तामीहोपहवै श्रियं। मनसकामम् आकुतिं वाचः सत्यमशीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वास्य मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे। नीचदेवी मातरं श्रियं वास्य मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां मे आवह जातवेदो लक्ष्मीमन्पगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वान् विन्देयं पुरुषानहम्। यः शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं। सूक्तं पञ्चदशं च श्रीकामः सततं जपेत। पद्मानने पद्मविपद्यपत्रे पद्मप्रिये पद्मदलायताक्षि। विश्वप्रिये विष्णो मनो अनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। पद्मानने पद्म ऊरु पद्माक्षि पद्मसम्भवे। तन्मे भजसि पद्माक्षि येन सौख्यं लभामयम्। अश्वदायि गोदायि धनदायि महाधने धनं मे जुषतां देवी। सर्वकामांश्च देहि मे। पुत्रपौत्रधनं धान्यं हस्त्याश्वाश्वत्रीरथं। प्रजानां भवसि माता
आयुष्मन्तं करोतु मे। धनम् अग्निर्धनं वायुधनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनम् अश्विना। वैन्ते सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो न शुभामति भवन्ति कृतपुण्यानां भक्त्या श्रीसूक्तजापिनाम। सरसिजनिलये सरोजहस्ते ध्वलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमाम्यच्युतवल्लभां। महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। आनन्दः कर्दमः श्रीद चिकलित इति विश्रुता ऋष्यः श्रियपुत्राश्च श्रीदेवीर्देवतामता। ऋणरोगादिदारिद्र्य पापपक्षुदपमृत्यव भयशोकमनस्तापा नश्यन्तु मम सर्वदा। श्रीवर्चस्वमायुष्य मारोग्य मा विधा च क्षोभमानं महीयते। धनं धान्यं पशुं बहुपुत्र लाभं शतसंवत्सरं दीर्घमायुः। इति ऋग्वेदोक्तं श्रीसूक्तं सम्पूर्णम्।